ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ओम शांति शांति शांतिः। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ओम सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। ओम तपोभिः क्षीणपापानां शान्तानां वीतरागिणां मुमुक्षूणामपेक्षोऽयम् आत्मबोधोऽभिधीयते। द्विपञ्चाशत्तमश्लोकतः उच्चारणं कुर्मः। उपाधिविलयात् विष्णौ उपाधिविलयाद् विष्णौ विशेषं विषेन्मुनिः जले जलं वियद्व्योम्नि तेजस्तेजसि वा यथा यल्लाभान्नापरो लाभो यत्सुखान्नापरं सुखम् ज्ञानान्नापरं ज्ञानम् तद्ब्रह्मेत्यवधारयेत् यद्दृष्ट्वा न परं दृश्यम् यद्भूत्वा न पुनर्भवः यज्ञात्वा न परं ज्ञानम् तद्ब्रह्मेत्यवधारयेत् तिर्यगूर्ध्वमधः पूर्णम् सच्चिदानन्दमद्वयम्
अनन्तं नित्यमेकं यत् अनन्तं नित्यमेकं यत् तद्ब्रह्मेत्यवधारयेत्। तद्ब्रह्माद्यवधारयेत्। तत्र एकैकम् उपायं दर्शयित्वा, अर्थात यत्किमपि अनुभूयते जगति, यत्किमपि ज्ञानमस्ति जगति, दृश्यात्मकं वा श्रवणात्मकं वा स्पर्शात्मकं वा यादृशमपि ज्ञानमस्ति तत्सर्वं ब्रह्म एव इति अवधारयेत्। यथा केनोपनिषदि उक्तं प्रतिबोध विदितं मतम् इति। परमात्मा एव ज्ञानस्वरूपः। परमात्मा आनन्दस्वरूपः। परमात्मा एव सत्स्वरूपः। सत्स्वरूपः चित्स्वरूपः आनन्दस्वरूपः। यत्किमपि प्रतिभाति प्रतीयते अनुभूयते सत्स्वरूपत्वात्। यस्य कस्यापि अनुभूतिः इति ज्ञानं भवति। यस्य कस्यापि अनुभवः इति ज्ञानं भवति। तत् ज्ञानम् अपि परमात्मनः ज्ञानस्वरूपत्वात्। यत्किंचिदपि सुखम् आनन्दः वा किमपि अनुभूयते तत्सर्वमपि परमात्मनः आनन्दस्वरूपत्वात्। अतः यदपि अनुभूयते दृश्यते ज्ञायते अवलोक्यते तत्सर्वं परमात्मा एव इति भावयेत्। यत्र यत्र अनात्मभावः आगच्छति तस्य निरासः करणीयः, निराकरणं करणीयम्। अतः तदर्थमत्र उच्यते तद्ब्रह्मेत्यवधारयेत्। तद्ब्रह्म इति अवधारयेत्। तद्ब्रह्म इति अवधारयेत्। सर्वत्र तदेव उच्यते। अग्रे अपि तदेव अत्र आचार्यः निर्दिशन् अस्ति। कथं केन प्रकारेण अहं ब्रह्मास्मि इति भावना निरन्तरं तिष्ठेत् तदर्थं प्रयासः अस्ति। अग्रिमश्लोकः। अतद्व्यावृत्तिभेदैस्तु अतद्व्यावृत्तिभेदेस्तु वेदान्तैर्लक्ष्यते व्ययम्। वेदान्तैर्लक्ष्यते व्ययम्। वेदान्तैर्लक्ष्यते अखण्डानन्दमेकं यत् अखण्डानन्दमेकं यत् तद्ब्रह्मेत्यवधारयेत्। तद्ब्रह्मेत्यवधारयेत्। अतद्व्यावृत्तिभेदैस्तु वेदान्तैर्लक्ष्यते व्ययम्। अखण्डानन्दमेकं यत् तद्ब्रह्मेत्यवधारयेत्। अतद्व्यावृत्तिभेदैः तु वेदान्तैः लक्ष्यते अव्ययम् अनन्तं नित्यम् एकं यत् तत् ब्रह्म इति अवधारयेत् इति पदच्छेदः अस्ति। अन्वयं पश्यामः। वेदान्तैः वेदान्तैः अतद्व्यावृत्तिभेदैः तु अधः द्वितीये वाक्ये अस्ति यत्। तत् स्वीकुर्मः। यत् अनन्तरम् उपरि अन्तिम शब्दः अस्ति अव्ययम्। यत् अव्ययम् अखण्डम्
आनंदम एकम अथवा अखंडानंदम, यत्र समस्त पदमस्ति अतः अखंडानंदम एकम लक्ष्यते इति क्रियापदम उपरि अस्ति, उपरितनवाक्ये लक्ष्यते। तत् ब्रह्म इति अवधारयेत् इति अन्वयक्रमः अस्ति। वेदान्तैः, वेदान्तैः अर्थात् वेदान्तवाक्यैः इत्युक्ते उपनिषद् वाक्यैः। वेदान्तो नाम उपनिषत् प्रमाणम् इति वचः वाणी अस्ति। वेदान्तो नाम उपनिषत् प्रमाणम्, उपनिषत् प्रमाणमेव वेदान्तम्, उपनिषद् वाक्यानि इति प्रमाणम्। अतः वेदान्तैः अर्थात् उपनिषद् वाक्यैः वयं जानीमः ब्रह्मणः निरूपणं सर्वथा न शक्यते। सर्वथा न शक्यते इत्युक्ते इंद्रियादि द्वारा प्रत्यक्ष प्रमाणेन न शक्यते, अनुमान प्रमाणेन अपि न शक्यते। यतः अनुमान प्रमाणमपि प्रत्यक्षम् अधिकृत्य एव भवति, प्रत्यक्षं विना अनुमान प्रमाणमपि न संभवति। अन्ततो गत्वा सन्ति यद्यपि बहूनि प्रमाणानि, परन्तु तैः यतः तानि सर्वाणि प्रमाणानि प्रत्यक्षम् अधिकृत्य न संभवन्ति, तथापि एकं प्रमाणम् अस्ति यत् प्रमाणं यद्यपि प्रत्यक्षम् अधिकृत्य प्रत्यक्षं विना न संभवति इति नास्ति। अर्थात् प्रत्यक्षं विना न संभवति इति सत्यं, परन्तु न संभवति इति नास्ति इत्युक्ते तेन प्रमाणेन किंचित् पृथक् रीत्या, अर्थात् व्यावृत्ति दृष्ट्या, अस्ति इति दृष्ट्या न, एतद् न एतद् न एतद् न इति व्यावृत्ति तया दृष्ट्या तत्पथा ब्रह्म लक्षितुं शक्यते। अतः ब्रह्म लक्ष्यते, निर्दिश्यते। निर्दिश्यते इत्युक्ते यथा मार्गनिर्देशः भवति, कश्चन मार्गं निर्दिशति चेत् स्थानं तु न दृश्यते, परन्तु तत् स्थानम् एतेन मार्गेण गच्छति चेत् प्राप्तुं शक्यते, तथैव निर्देशः इति। अतः निर्दिश्यते वेदान्तैः, वेदान्तवाक्यैः, उपनिषद्वाक्यैः इत्यर्थः। एतदर्थं सर्वाः उपनिषदः सन्ति, तदर्थम्। अतः वेदान्तैः अतद्व्यावृत्ति भेदैः भेदः क्रियते। अर्थात् भेदः इत्युक्ते आत्म अनात्मनोः एकीकरणमस्ति। आत्मा अनात्मा इत्यनयोः मिश्रणं जातमस्ति, अध्यासः अस्ति। एतस्मात् कारणात् वस्तुतः आत्मानं विना अनात्मा किमपि कर्तुं न शक्नोति। यतः अनात्मा इत्युक्ते सम्पूर्णमपि जगत् जडत्वेन विद्यते, जड इति जडमिति। अतः न सामर्थ्यं किमपि, तत्सामर्थ्यम् आत्मनः एव लभ्यते, परन्तु प्रमुखतया सर्वत्र तज्जडमेव दृष्टिपथं भवति। न तावत् जडं दृष्टिपथं भवति, यया दृष्ट्या पश्यामः सा दृष्टि अपि स्वयं जड़ा, अर्थात् तदिन्द्रियमपि जडमेव अस्ति। अतः सर्वत्र अनात्मनः एव प्रभावः। यद्यपि आत्मानं विना न शक्यते, तथापि सर्वत्र प्रभावः, व्याप्तिः, मूलप्रभावः आत्मनः, परन्तु दर्शनं, प्राप्तिः, अनुभवः अनात्मनः एव भवति। अतः अनात्मा एव सर्वत्र दृश्यते,
अनात्मानमधिकृत्य एव सूच्यते। तदर्थमेव उदाहरणं यथा आत्मा अहम इति, परन्तु अहम इति एतस्य परिचयः कथमस्ति? स्वामी अक्षयानन्दः। स्वामी अक्षयानन्दः इति स्वामी अक्षयानन्दः इति कथनेन बहवः स्वामिनः दृश्यन्ते। किं ते सर्वे अक्षयानन्दाः सन्ति? नैव। अर्थात किंचन देहमधिकृत्यैव देहधारी कश्चन तस्य किंचित भिन्नम एकं दृश्यमस्ति, सः भवितुमर्हति। अतः सः भेदः कस्मात् प्राप्तः? देहेन। अतः देहमधिकृत्य परिचयः। यदि देहमधिकृत्य परिचयः अस्ति तर्हि देहः आत्मा अस्ति वा? देहः तु आत्मा नास्ति। तथैव देहं त्यक्त्वा इन्द्रियाणि अधिकृत्यपि भवितुमर्हति। अतः देहमधिकृत्य इन्द्रियाणि अधिकृत्य, इन्द्रियाणि अधिकृत्य इत्युक्ते तस्य सूक्ष्मदेहस्य भावम् अधिकृत्यपि कश्चन तेजस्वी महात्मा इति तेजस्वितां स्वीकृत्य आभा इति तस्य प्रतिभां दृष्ट्वा, अर्थात प्रतिभा तु बुद्धेः भवति, बुद्धि प्रतिभा उच्यते। एवं इंद्रियादिकं स्वीकृत्य परिचयः आहत्य यथा अपि परिचयः यथा अपि बोधः भवति। तत्सर्वं पुरतः विद्यमानं किमस्ति? देहादिकम् अनात्मा एव अस्ति। अतः अनात्मा एव दृष्टिपथं भवति। इत्युक्ते दृष्टेः अनुभवस्य विषयः भवति। आत्मा तु स्वयं अनुभवस्य विषयः न भवति। अतः श्रुतयः उपनिषदः वेदान्तवाक्यानि किं कुर्वन्ति? आत्मानं बोधयितुं शब्दद्वारा उपायेन प्रयासं कुर्वन्ति। कः उपायः इत्युक्ते यं देहम् अधिकृत्य भवान् अहम् आत्मानम् इति अधिकृत्य अहम् आत्मा इति चिन्तयति, देहः आत्मा न। यानि इन्द्रियाणि अधिकृत्य आत्मानं चिन्तयति तानि इन्द्रियाणि अपि आत्मा न, अर्थात अहम न। एतदर्थं नेति नेति इति वेदानां प्रक्रिया अस्ति। नेति इत्युक्ते न इति, देहः पुरतः आगतं न इति, इन्द्रियाणि अधिकृत्य न इति, मनः अधिकृत्य न इति, नेति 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 नेति। अन्ततो गत्वा यत्र नेति इति वक्तुं न शक्यते, एतत् इति अपि वक्तुं न शक्यते। यतः यत्र यत्र नेति नेति उक्तं तत्र तत्र चक्षुषः विषयः, बुद्धेः विषयः अभवत्। इदानीं आत्मा तु चक्षुषः बुद्धेः अपि विषयः नास्ति। अतः इति अपि वक्तुं न शक्यते। परन्तु तदेव आत्मा इति कारणात् नेति अपि वक्तुं न शक्यते। तत्र एव गत्वा श्रुतिः तिष्ठति। श्रुतिः महिम्नः शिवमहिम्नः स्तोत्रे चकितम् अभिधत्ते श्रुतिरपि इति उच्यते। श्रुतिः अपि यत्र गत्वा चकितम् अभिधत्ते, आश्चर्यचकिता सती तिष्ठति, न किमपि वक्तुं शक्नोति, न किमपि स्फुरति इत्यर्थः। एवं परमात्मनः प्रक्रियया
बोधम कारयति श्रुति वेदांत वाक्यानि भेदम दर्शयति आत्म अनात्म भेदम दर्शयति विवेकम कारयति अतः वेदैः कीदृशैः भेदैः वृत्तिभेदैः वृत्तिभेद इत्युक्ते वृत्तिः नाम अंतःकरणस्य वृत्तिः विचारः विवेकद्वारा विचारद्वारा कथं विचारं करोति अतत्व्यावृत्ति अतत् न तत् इति अतत् तत् इति परमात्मनः नाम अस्ति तत्सत् परमात्मने नमः भगवद्गीतायाम् आदौ एव आगच्छति तत्सत् परमात्मने नमः तत् परमात्मनः नाम अस्ति तत् तत् शब्देन परमात्मा उच्यते अतः तत् इति ब्रह्म परमात्मा अतत् इत्युक्ते न तत् इति अतत् यत् तत् परमात्मा ब्रह्म नास्ति तत् अतत् अर्थात यथा तत् इति परमात्मा इत्युक्ते तदिति आत्मा आत्मा एव परमात्मा ब्रह्म चैतन्यम यदि आत्मानम् अधिकृत्य पश्यामः तत् इति आत्मा न आत्मा इति अनात्मा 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 इत्युक्ते अनात्मनः विषये एव एतावती चर्चा अस्ति वयम् आरम्भतः पठन्तः स्मः सर्वं मनः बुद्धिः देहः इन्द्रियाणि सर्वम् अनात्मक्षेत्रे एव अनात्मानः एव अतः न आत्मा इति अनात्मा न तत् इति अतत् इत्युक्ते यम् अधिकृत्य अहम इति बोधः अर्थात देहम् अधिकृत्य मनः अधिकृत्य बुद्धिम् अधिकृत्य बोधः अस्ति तेषां सर्वेषां निरासः करणीयः अस्ति निरसनं करणीयम् अस्ति इति एव अर्थात नेति नेति इति प्रक्रियया वयं निरासं कुर्मः तदेव उच्यते अतद्व्यावृत्ति अर्थात न इति आत्मनः विषये यदा चिंता एषः किम् एतत् किम् न इति अर्थात नेति नेति इति धिया विचारः करणीयः नेति तो अतद्व्यावृत्ति भेदैः तु यत् यत् इत्युक्ते यस्य निर्धारणं यत् तत् इति शब्दद्वयस्य प्रयोगः अस्ति यथा सर्वनाम शब्दः अस्ति यत् तत् यस्मिन् तस्मिन् यः सः या सा इति प्रयोगः क्रियते यत् इति वदति चेत् तस्य निर्देशः भवति तत् अतः यत् लक्ष्यते वेदान्तैः अतद्व्यावृत्तिभेदैः लक्ष्यते इति एतेन सह अन्वयः आगमिष्यति तर्हि यत् लक्ष्यते तत् इति कथनम् अतः यत् लक्ष्यते तत् कीदृशमस्ति प्रथमं तस्य स्वरूपनिर्धारणं क्रियते तत् अव्ययम् अखण्डानन्दम् एकम् इति शब्दैः तत्र सूच्यते यत् अव्ययम् इत्युक्ते न व्ययमिति अव्ययं व्ययरहितम् इत्युक्ते यस्मिन् विकारादयः न सन्ति तदेव अव्ययम् अव्ययम् इति जगति अनात्मानः ये सन्ति अनात्मानं पश्यति चेत् सर्वत्र विकार गुणः अस्ति विक्रिया अस्ति कदाचित् अस्ति इति दृश्यते कदाचित् नास्ति इति दृश्यते उत्पद्यते नश्यते वर्धते विपरिणमते अपक्षीयते एते सर्वे भी विकाराः आत्मा एकमात्रम् अस्ति यस्मिन् विकाराणां स्पर्शः अपि नास्ति अतः आत्मा अव्ययः इति उच्यते
यस्मिन् न कदापि किंचिदपि परिवर्तनम, परिवर्तनमपि कथं भवेत्? परिवर्तनं न शक्यते। किमर्थं? तस्य खंडनं न संभवति। यस्य खंडनं संभवति तत्र तस्य भागः भवति। भागः भवति चेत् तस्य नामपि कर्तुं शक्यते। यस्य खंडनं न संभवति, यत् एकमेव अस्ति, यदि द्वयम् अस्ति चेत् परस्परं संस्पर्शं प्राप्य विकारः संभवति। एकमेवाद्वितीयं ब्रह्म परमात्मा, तत्र अन्यः अस्ति चेत् अन्येन सह संगः संभवति, संपर्कः संभवति। अन्यः नास्ति किमपि, नान्यत् न अन्यत् किमपि वर्तते। अतः तत् कीदृशमस्ति? अखण्डम्, अर्थात् अद्वयम्, एकमेव आनन्दस्वरूपम्, सदा सर्वदा स्वरूपतः आनन्दस्वरूपमेव एकम्। यत् अव्ययम् अखण्डम् आनन्दम् एकम् अखण्डानन्दम् एकम् तत् ब्रह्म इति अवधारयेत्, तद् ब्रह्म इति चिन्तयेत्। एवं निरन्तरं चिन्तनं, प्रतिदिनं चिन्तनं भवति। भवन्तः कथम् इति जानन्ति? यथा निर्वाणषटकस्तोत्रम् अस्ति। निर्वाणषटकस्तोत्रम् एतस्याः प्रक्रियायाः कृते उदाहरणमस्ति। मनोबुद्ध्यहङ्कारचित्तानि नाहं, न च श्रोत्रजिह्वे न च घ्राणनेत्रे, न च व्योमभूमि न तेजो न वायुः, चिदानन्दरूपः शिवोऽहं शिवोऽहं। निरन्तरं चिन्तनं करणीयं। मनः नाहं मनः, मनोबुद्ध्यहंकार चित्तानि नाहं। नाहम अर्थात न अहम, नाहम मनः, नाहम बुद्धिः, नाहम अहंकारः, नाहम चित्तम, नाहम श्रोत्रम, नाहम जिह्वा अर्थात इंद्रियादिकमपि अहम नास्मि, नाहम घ्राणम, अहम नाहम व्योम आकाशम, नाहम भूमि, नाहम तेजः, नाहम वायुः। एकैकस्य निराकरणं। नेति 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 नेति, प्राणः नेति, अपानः नेति, व्यानः नेति, उदानः नेति। तथैव अन्नमयः कोशः नेति, प्राणमयः कोशः नेति, विज्ञानमयः कोशः नेति, आनंदमयः कोशः वा नेति। कर्मेन्द्रियाणि स्वीकृत्य नेति, ज्ञानेन्द्रियाणि स्वीकृत्य नेति, गुणान् स्वीकृत्य द्वेषी क्रोधी नाहं, न मयि दोषः नाहं दोषी, ना तथा नाहं गुणी, गुणी वा निर्गुणी वा। अतः न मे द्वेष रागौ न मे लोभ मोहौ, मदो नैव मे नैव मात्सर्य भावः, न धर्मो न चार्थो न कामो न मोक्षः, चिदानंद रूपः शिवोऽहं शिवोऽहम्। एवं निरन्तरं चिन्तनं दर्शयति। कथमिति? नेति नेति इति प्रक्रियया। तदेव उच्यते अतद्व्यावृत्ति भेदैः। नेति नेति इति कृत्वा स्वात्मानं लक्ष्यते। कस्मात् लक्ष्यते? वेदांत वाक्यैः लक्ष्यते, वेदांत वाक्यैः निर्दिश्यते आत्मा। एवं इति सर्वदा सर्वत्र पुरतः विद्यमानं यत्किमपि पश्यति, यदवगच्छति, यत् यत् पश्यति चक्षुर्भ्यां तत्तत् ब्रह्मेत्यवधारयेत्। यत् यत् यद्यत् वदति अर्थात वागिंद्रिय द्वारा तत्तत् ब्रह्म इति चिन्तयेत्। अर्थात यस्य कस्यापि स्पर्शं करोति, स्पर्श द्वारा ज्ञानं भवति, तत्तत् ब्रह्म इत्यवधारयेत्। तत् ब्रह्म
इत्युक्ते जगति यस्य कस्यापि बोधः भवति तत्र बोधसमये अनात्मानं त्यक्त्वा तत्र अतत् इति यः बोधः अस्ति तत् त्यक्त्वा तत् इति बोधः इत्युक्ते अस्माभिः बहुवारं दर्शितं चिन्तितं चर्चितम् अस्ति पदार्थः अस्ति चेत् अस्तित्वम् इति परमात्मबोधः पदार्थस्य ज्ञानं भवति बोधः भवति परमात्मा ज्ञानस्वरूपः अतः तद् ब्रह्म एव अस्ति भाति प्रियम् इति ब्रह्मरूपम् अस्ति नाम रूप इति निरन्तरं परिवर्त्यते अतः यस्य निरन्तरं परिवर्तनमस्ति तत् ब्रह्म भवितुं नार्हति एवं पंच अंशैः वयं जगतः सर्वपदार्थान् निरन्तरम् अनुभवामः केवलं तस्मिन् समये अस्माभिः विवेकः करणीयः भवति चिन्तनीयं भवति तावदेव इति एतस्य श्लोकस्य तात्पर्यम् इतोपि अनन्तरं ब्रह्म परमात्मा एव निरतिशय आनंद स्वरूपः अस्ति अर्थात प्रत्येकमपि मनुष्यः किमिच्छति तादृशम् आनन्दम् इच्छति यत् सर्वदा तिष्ठेत् कदापि न्यूनं न भवेत् तादृशम् आनन्दम् इति केवलं ब्रह्म एव स्वरूपतः अतः निरतिशय आनन्दम् इति ब्रह्म इति उच्यते तदेव इदानीम् अग्रिमश्लोकद्वारा सूचयन्नस्ति आचार्यः श्लोकं पश्यामः अखण्डानन्दरूपाय अखण्डानन्दरूपाय तस्यानन्दलवाश्रिताः तस्यानन्दलवाश्रिताः ब्रह्माद्यास्तारतम्येन ब्रह्माद्यास्तारतम्येन भवन्त्यानन्दिनोऽखिलाः भवन्त्यानन्दिनोऽखिलाः अखण्डानन्दरूपस्य तस्यानन्दलवाश्रिताः ब्रह्माद्यास्तारतम्येन भवन्त्यानन्दिनोऽखिलाः अखण्डानन्दरूपस्य तस्य आनन्दलवाश्रिताः ब्रह्माद्याः तारतम्येन भवन्ति आनन्दिनः अखिलाः इति पदच्छेदः अखण्डानन्दरूपस्य तस्य आनन्दलवाश्रिताः ब्रह्माद्याः अखिलाः तारतम्येन आनन्दिनः भवन्ति इति अन्वयक्रमः अर्थापि सरलः एव अस्ति अखण्डानन्दरूपस्य तस्य इत्युक्ते तस्य ब्रह्मणः स्वरूपं किमस्ति अखण्डानन्दरूपम् अर्थात ब्रह्म स्वरूपतः आनंद स्वरूपम् अस्ति सच्चिदानन्दः इति उच्यते परंतु आनंद स्वरूपता कथमस्ति ब्रह्मणः अखण्डम् अखण्डानंद रूपः तस्य अखण्डानंद रूपस्य ब्रह्मणः परमात्मनः चैतन्यस्य आनन्दलवाश्रिताः अर्थात तस्य एव आनंद महासागरस्य जलबिन्दवः इव आनंदबिन्दवः एते सर्वेपि के ब्रह्माद्याः
अखिलाः ब्रह्माद्यः आदौ प्रप्रथमं ब्रह्मणः उत्पत्ति भवति। अतः आदौ कः ब्रह्मा, ब्रह्मा आदौ येषां सर्वेषां प्राणिनां जीवानां सः ब्रह्माद्यः। अतः ब्रह्माद्याः, आद्यः ब्रह्माद्याः इत्युक्ते सर्वप्राणिषु ब्रह्मातः आरभ्य सर्वेपि प्राणिनः अखिलाः, सर्वेपि जीवाः, सर्वजीवाः प्राणिनः तारतम्येन आनन्दिनः भवन्ति। तारतम्येन, तारतम्येन इत्युक्ते उच्चावचक्रमेण ब्रह्मा इति प्रथमजः प्रजापिता, ततः पुनः सृष्टिः, सृष्ट्याम् अन्ये ये उत्पन्नाः इत्युक्ते ऋषयः मन्वादयः ब्रह्मा द्वारा ये जाताः, पुनः तेभ्यः अर्थात ऋषिभ्यः अग्रे सृष्टिः जाता। अतः प्रायः कश्यप सृष्टिः एव सर्वत्र। तेभ्यः ऋषिभ्यः एषा या सृष्टि अग्रे वर्धिता, ततः मनुष्याः इदानीं न केवलं मनुष्याणां सृष्टिः, सर्वेषां प्राणिनां सृष्टिरपि ब्रह्माजी द्वारा अस्ति। आदौ ब्रह्माजी सर्वप्राणिनां निर्माणं कृत्वा स्वस्य कलां दृष्ट्वापि सः न प्रसन्नः। सन्तोषकरमेकमपि निर्माणं नासीत्। अतः अन्ततो गत्वा मनुष्यं निर्माय ब्रह्मा प्रसन्नः अभवत्। इदानीं मम सम्यक् कृतिः आगता इति। अतः मनुष्यान् विहाय अन्ये अपि ये प्राणिनः सन्ति, पशवः सन्ति, जलचराः, नभचराः, स्थलचराः, सर्वेपि जीवाः ब्रह्मणः एव सृष्टिः, ब्रह्माजी द्वारा एव उत्पन्नाः सन्ति। अतः एते सर्वेपि अर्थात एषा संपूर्णापि सृष्टिः तेषां सर्वेषामपि आनन्दानुभूतिः अस्ति। परन्तु तेषाम् आनन्दानुभूतिः तेषां तत्तत् उपाधिक्रमेण अस्ति। यथा उपाधिः तेषां वृक्षाणाम् उपाधिः वृक्षाणाम् आनन्दस्य परिसीमा अस्ति। पक्षिणाम् उपाधिः पक्षिणाम् आनन्दस्य परिसीमा अस्ति। कदाचित् अन्येषाम् अपेक्षया पक्षिणः अन्यत्रपि आनन्दं प्राप्तुं शक्नुवन्ति, वयं न शक्नुमः। यथा केवलं 200 मिलीलीटर् जलं चेतपि पक्षिणः सम्यक् स्नानं कृत्वा आनन्दं कर्तुं शक्नुवन्ति, वयं न शक्नुमः। अस्माकं कृते स्नानं न शक्यते, अतः स्नानारूपानन्दं यथा पक्षिणः स्वीकुर्वन्ति वयं न शक्नुमः। परन्तु ते अपि आनन्दं प्राप्नुवन्ति। आहत्य सर्वेपि स्वस्व उपाधि दृष्ट्या आनन्दम् अधिकं न्यूनम् आनन्दं प्राप्नुवन्ति इति अस्ति। तारतम्येन उपाधि दृष्ट्या तारतम्येन आनन्दं प्राप्नुवन्ति। एवं क्रमं पश्यामः चेत् मनुष्येषु अपि ये संसारे निमग्नाः सन्ति तेषाम् अपेक्षया ये संसारं त्यक्त्वा उपविष्टाः सन्ति तेषाम् आनन्दः प्रसन्नता महती अस्ति। बहु आनन्दिताः सन्ति। तेषाम् अपेक्षया यथा अन्यः कश्चन लघु उद्योगी अस्ति, तस्य अपेक्षया कश्चन महा उद्योगी अस्ति। तस्य समीपे अधिकाः जनाः, अधिकं धनम्, अधिका सम्पत्तिः, सः इतोपि अधिकम् आनन्दं प्राप्नोति। अर्थात तस्य इतोपि सः यदिच्छति प्राप्तुं शक्नोति, यतः अधिकम् आनन्दम् इति। एवं आनन्दे अपि तारतम्यता अस्ति।
आहत्य एतत् सर्वं किं निर्दिशति इत्युक्ते सर्वेषु तेषाम् एकं तु कर्मणाम् आधारेण उपाधिः अर्थात समानः समाना उपाधिरस्ति चेदपि यथा मनुष्यः परंतु मनुष्येषु अपि कर्म आधारेण केचन सुखिनः केचन दुःखिनः केषाञ्चन सुखम अल्पम अल्पकालीयम अल्पांशं वा केषाञ्चन सुखम अधिकम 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 इति वर्तते एतत् सर्वम् उपाधि तारतम्येन अस्ति परन्तु मनुष्याणाम् अपेक्षया अन्येषां पश्यामः चेत् तेषाम् अपेक्षया अन्येषां पश्यामः चेत् बहुभेदाः सन्ति अर्थात् किमस्ति एवं यथा तैत्तरीय उपनिषदि निर्दिशति श्रुतिः यः सांसारिक विषयेषु संलग्नः अस्ति तस्य किं सुखम् इति वयं कल्पनां कर्तुं शक्नुमः तेन किं प्राप्यते यः विरक्तः अस्ति सांसारिक विषयान् सर्वान् पृष्ठतः त्यक्तवान् अस्ति ज्ञानेन स्वात्मनः परिचयेन स्वस्वरूप अवगमनेन न तु एवमेव त्यक्तवान् न लभ्यते यथा आम्लं द्राक्षाफलम् इति कथयति तस्य कृते तत् आम्लं प्राप्तुम् अशक्यम् अतः आम्लं गोपाल जी म्यूट स्थापयतु तस्य तात्पर्यं किमस्ति सर्वं प्राप्यते इति अस्ति चेत् किमपि न प्राप्यते इति चेत् द्वयोः मध्ये भेदः भवति अस्तु आशयम् अवगतवन्तः श्रुतिषु इत्युक्ते किं सूच्यते ये विरक्ताः सन्ति ज्ञानेन स्वरूपम् अवगत्य आत्मनि एव सन्तुष्टाः अर्थात परमात्मानम् अवगत्य आत्मानम् अवगत्य तस्मिन्नेव आनन्दसागरे तिष्ठन्ति तेषां कृते जगतः सर्वं वैभवं सर्वमपि क्षणिकमस्ति तुच्छमस्ति परन्तु जगति ये विद्यमानाः सन्ति तेषां तारतम्यता कथमस्ति इति श्रुतिः स्वयं दर्शयति ब्रह्मानन्द मीमांसास्ति तैत्तरीय उपनिषदि तत्र भीषास्मात् वातः पवते ततः आरभ्य तस्मिन् आगच्छति भवन्तः स्वयमपि द्रष्टुं शक्नुवन्ति कदाचित् पश्यन्तु सुखेन केवलं किञ्चित् स्मारयामि अत्र सैषा आनन्दस्य मीमांसा इति उच्यते आनन्दस्य मीमांसा अस्ति कथमस्ति युवा स्यात् साधु युवाध्यायकः आशिष्टो दृढिष्ठो बलिष्ठः तस्य इयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एकः मानुषम् आनन्दः अर्थात मनुष्यस्य आनन्दः इति उच्यते सः एकः आनन्दः मानुषं मनुष्य संबंधं मनुष्यस्य आनन्दः अस्तु ते ये शतं मानुषाः तादृशम् एकशतं मनुष्याः चेत् तत् किं ये शतम् आनन्दाः स एको मनुष्य गन्धर्वाणाम् आनन्दः एकस्य अर्थात शतगुणम् आनन्दम् अधिकृत्य मनुष्य गन्धर्वाणाम् इत्युक्ते पृथिव्याः सम्पूर्णं धनं सम्पत्तिं सर्वं स्वीकृत्य एकस्य यः आनन्दः अस्ति यः एतत् सः आनन्दम् अनुभवति
तस्य शतगुणम् आनन्दः भवति मनुष्य गन्धर्वाणां तथैव तेषां शतगुण आनन्दं स्वीकृत्य पश्यामः चेत् देवगन्धर्वाणाम् आनन्दः ततोपि शतगुणम् आनन्दं यदि गुणीकृत्य पश्यामः चेत् तर्हि पितॄणाम् आनन्दः भवति ततोपि शतगुणं यदि पश्यामः आजानदेवानाम् आनन्दः भवति ततोपि शतगुणं यदि कुर्मः कर्मजदेवानां कर्मदेवानाम् आनन्दः भवति ततोपि शतं गुणं यदि कुर्मः तदा ये इन्द्रादिदेवाः तादृशानां तेषाम् आनन्दः भवति ततोपि शतगुणं कुर्मः चेत् इन्द्रलोके स्वर्गलोके विद्यमानदेवानां शतगुणं कुर्मः चेत् तस्य देवेन्द्रस्य आनन्दः भवति इन्द्रस्य आनन्दः भवति ततोपि शतं गुणं कुर्मः चेत् प्रजापतेः बृहस्पतेः अर्थात् ब्रह्मणः इत्युक्ते सर्वेषाम् आनन्देषु तारतम्यता अस्ति अधिकं न्यूनं तेषाम् इत्येव अत्र एतस्मिन् श्लोके आचार्यः दर्शयति ब्रह्माद्याः अर्थात ब्रह्मा जी प्रजापति ही ततः आरभ्य सर्वेषां प्राणिनां सुखेषु तारतम्यता अस्ति एतत् सर्वं ब्रह्मणः अपि आनन्दः सुखं यदस्ति तत् चैतन्य घन परमात्मनः आनंद सागरस्य बिन्दुमात्रमेव अस्ति ब्रह्मणः आनन्दः बिन्दुमात्रमेव ततोपि अस्माकं मनुष्याणां मात्रायां कियत् इति चिन्तयितुं शक्यते गणना तु न शक्यते चिन्तयितुं शक्यते मापनं न शक्यते एवं तात्पर्यं किमस्ति तथापि मनुष्यः अस्तु चिन्तयामः अत्र आचार्यस्य तात्पर्यं किमस्ति अस्माकं सर्वेषां सन्तुष्टिः आनन्दः यत्किमपि अस्ति तत्तु वयं यदि एवं अत्र केवलं स्वरूपे तिष्ठामः तस्मात् यदि स्वरूपतः संपूर्णतः स्वरूपबोधः भवति केवलं ज्ञान समये पठन समये अध्ययन समये पूजा समये ध्यान समये किंचित कतिचन निमेषानां ध्यानं कृत्वा कथं शान्तिः अनुभूयते कथं सुखम् अनुभूयते किंचित ईश्वर चिंतनं कृत्वा कथं सुखम् अनुभूयते यदि स्वरूपे अवस्थानं भवति आत्मनि यदि स्थितिः भवति तर्हि तत् सुखं कियत् इति कल्पयन्तु तदर्थमेव बोधयितुम् अत्र किमुच्यते तस्य आनन्दलवाश्रिताः तस्य परमात्मनः आनन्दलवे आनन्दकणे आनन्दबिन्दौ स्थिताः एते सर्वेपि अखिलाः ब्रह्माद्याः अखिलाः प्राणिनः सर्वेषां प्राणिनां सुखम् अर्थात् आनंद सागरः परमात्मा सच्चिदानन्दघन स्वरूपः तदेव अहम् इति बोधः यदि सर्वदा भवति चेत् अहम् अन्येषां सर्वेषां प्राणिनां दृष्ट्या अन्ये प्राणिनः किंचित् किंचित् सुखं प्राप्तुं परन्तु वयं कुत्र निमज्जनं कुर्मः आनंद सागरे सुख सागरे स्वस्वरूपे इत्यर्थः एवं सदा सर्वदा चिन्तनीयम् इति तात्पर्यमस्ति अग्रिमश्लोकः तद्युक्तमखिलं वस्तु तद्युक्तमखिलं वस्तु व्यवहारस्त्वति प्रियः व्यवहारप्रियः तस्मात् सर्वगतं ब्रह्म तस्मात् सर्वगतं ब्रह्म क्षीरे सर्पिरिवाखिले सर्पिरिवाखिले तद्युक्तमखिलं वस्तु व्यवहारस्त्वति प्रियः
तत्सर्वगतं ब्रह्म क्षीरे सर्पिवाखिले तद्युक्तम अखिलम वस्तु व्यवहारः तु अतिप्रियः तस्मात् सर्वगतं ब्रह्म क्षीरे सर्पिः इव अखिले। उत्तमं दृष्टान्तमस्ति, उत्तमं कथनमपि अस्ति। अन्वयं पश्यामः। तद्युक्तम् अखिलं वस्तु व्यवहारस्तु अतिप्रियः अखिले क्षीरे सर्पिः इव। तस्मात् तस्मात् अखिले क्षीरे सर्पिः इव ब्रह्म सर्वगतम् इति अन्वयः। अर्थात तद्युक्तम, तद्युक्तम इत्युक्ते पूर्वश्लोके आनन्दस्य वर्णनं कृतं। तद्युक्तम इत्युक्ते आनंद यदा यदापि तत् एतत् इदम् इत्यादि सर्वनाम शब्दानां प्रयोगः क्रियते तदा तस्मात् अनुक्षणं पूर्वं तस्य उल्लेखः कृतः भवति, ततः एव अन्वयः स्वीकरणीयः। अतः तद्युक्तम् इत्युक्ते आनन्दस्वरूपयुक्तम्, आनन्दयुक्तम्, आनन्दयुक्तम् अखिलं वस्तु। किमर्थं? सर्वगतं ब्रह्म, ब्रह्म आनन्दस्वरूपः अस्ति। उदाहरणं यथा 5 लीटर जलं स्वीकरोतु, तस्मिन् 5 लीटर जले शर्करां स्थापयतु, जम्बीररसं स्थापयतु, तस्मिन् किञ्चित् मधुरिकायाः अपि चूर्णं स्थापयतु, तेन शीतलता अधिका भवति। उष्णकाले यदि भारते केऽपि सन्ति तेषां कृते पातुं जलं सम्यक् भवति। तस्मिन् किञ्चित् पुदीना इति तस्य किञ्चित् ड्राप् वा पर्णानि वा ततः रसं निष्कास्य स्थापयतु, इतोपि सुमधुरं भवति। अस्तु, रसः अस्ति। इदानीं 5 लीटर रसः अस्ति, 5 लीटर रसः। 5 लीटर रसस्य उपरितः एकचमसं स्वीकरोति, तस्य स्वादः कथमस्ति इति। मध्यतः एकचमसं स्वीकरोति, तस्य स्वादः कथमस्ति। अन्ततः 1 लीटर स्वीकरोति चेत् तस्य स्वादः कथमस्ति। सर्वत्र समानमेव भवति, सर्वत्र मधुरं भवति। यदि 5 लीटर मध्ये अस्माकम् अनुभवः अस्ति, समग्र समुद्रस्य अपि अनुभवः अस्ति खलु। क्षारं जलं प्राप्यते, समुद्रस्य यस्य कस्यापि भागतः जलं स्वीकुर्मः चेत् कथमस्ति क्षारं। तथैव यथा क्षारसमुद्रः अस्ति, तथैव इक्षुरससमुद्रः अपि अस्ति, यत्र समग्रं जलम् इक्षुरसः इव मधुरम् अस्ति, अर्थात् सुखेन पातुं शक्यते। यथा मार्गे इक्षुरसं पातुं तिष्ठामः तद्वत् तथा चषकं स्वीकृत्य पिबतु सर्वत्र। इदानीं कल्पनां कुर्मः, अद्वयं परमात्मा एव सर्वत्र अस्ति इति स्पष्टं। परमात्मा स्वयं आनन्दस्वरूपः अस्ति, तर्हि सर्वत्र आनन्दव्याप्तिः अस्ति वा नास्ति? इदानीं सर्वत्र आनन्दव्याप्तिः अस्ति चेत् यत्किमपि स्वीकरोतु, अर्थात् तस्मात् जलात्, मधुरजलात् यदि एकमपि कणं स्वीकरोति चेत् मधुरं भवति। तथैव अत्र समग्र सृष्ट्याम् एकमात्रम् अद्वयं परमात्मा आनंद स्वरूपः अस्ति। अतः
कुत्रापि गच्छतु किमपि भवतु यत्किमपि पदार्थत्वेन वस्तुरूपेण पश्यति चेत् वस्तुतः तत्र किमस्ति परमात्मनः आनन्दस्वरूपस्य दर्शनं भवेत्। तदेव दर्शयति तद्युक्तम् अखिलं वस्तु व्यवहारस्तु अतिप्रियः यतः परमात्मा स्वयं प्रियः आनन्दस्वरूपः सुखस्वरूपः तस्मिन् परमात्मनि एव अधिष्ठान चैतन्ये समग्रं विश्वम् अहं त्वं ते एते एतानि तानि सर्वमपि तस्मिन् परमात्मनि अस्ति। अतः तैः सह व्यवहारः मम भवता सह भवत्या सह व्यवहारः अतः व्यवहारमाधुर्यमस्ति। अस्माकं वस्तूनाम् उपयोगः वस्तूनि इच्छामः किमर्थं प्रियता अस्ति प्रियं भवति तस्मात् वस्तूनि स्वीकुर्मः प्रियता तत्प्रियत्वं व्यवहारेषु प्रियत्वं सर्वत्र यत्र यत्र सुखानुभूतिः अस्ति यस्मिन् पदार्थे सुखानुभूतिः इति कल्प्यते दृश्यते अनुभूयते वा तत्सर्वं किमस्ति परमात्मनः एव स्वरूपमस्ति आनन्दस्वरूपं तस्मात् व्यवहारः अपि अत्यन्तं प्रियः भवति। कथम् एतद् यथा अखिले क्षीरे अस्माकं समीपे यावदपि क्षीरमस्ति तस्मिन् क्षीरे घृतमस्ति उत न घृतमस्ति तस्मिन् क्षीरे घृतं कुत्र अस्ति केवलम् उपरि विद्यमाने संताने एव क्षीरमस्ति अथवा संपूर्णे घृतमस्ति अथवा संपूर्णे क्षीरे घृतमस्ति केवलं संताने क्षीरं नास्ति संतानं सन्ततिः इत्युक्ते उपरि यत् लेयर् आगच्छति तत् दृढमेकं तदेव सन्ततिः संस्कृतभाषायाम् उच्यते संतानं तत् संताने एव घृतमिति न समग्रे क्षीरे घृतमस्ति अतः मथने कृते सति सर्वतः क्षीरं प्राप्यते यथा स अखिले क्षीरे सर्पिः घृतं तथैव अखिल ब्रह्मांडे सर्वत्र परमात्मनः आनन्दस्वरूपमस्ति तस्मात् सर्वगतं ब्रह्म सर्वत्र अस्ति एतस्मात् कारणात् ब्रह्म आनन्दस्वरूपमिति इत्यस्मात् कारणात् सर्वत्र आनन्दस्वरूपता अस्ति अतः वस्तूनि अस्माकं कृते सुन्दराणि दृश्यन्ते हिमालयम् आगच्छतु यत्र कुत्रापि तिष्ठतु जनाः अत्र आगत्य किं वदन्ति कुत्रापि तिष्ठतु अत्र बैकग्राउंड निमित्तं चिन्तनीयमेव नास्ति यत्र कुत्रापि स्थित्वा चित्रं स्वीकरोतु सम्यक् बैकग्राउंड आगच्छति अर्थात् न चेत् किमस्ति जनाः बैकग्राउंड दृष्ट्वा चित्राणि स्वीकुर्वन्ति अत्र आगच्छतु सम्यक् बैकग्राउंड अस्ति अत्र स्वीकरोतु हिमालये कुत्रापि चित्रं स्वीकरोतु सम्यक् बैकग्राउंड अस्ति उत्तममेव अस्ति तदा उदाहरणं यत्र कुत्रापि सृष्टौ पश्यामः तर्हि सृष्ट्यां सौन्दर्यं दृश्यते किमपि निर्माणं कुर्मः तदा वस्तूनामपि सौन्दर्यम् इवन् जनाः गृहनिर्माणं भवननिर्माणं कुर्वन्ति भवनानि अपि गृहाणि अपि कथं सुन्दराणि दृश्यन्ते सर्वमपि सर्वत्र यत्किमपि सौन्दर्यं सुन्दरता अस्ति तत्सर्वं सौन्दर्यं परमात्मनः स्वरूपान्तर्गतं स्वरूपस्यैव अस्ति अतः वयं यत्किमपि व्यवहारं कुर्मः तत्सर्वं सुखात्मकम् आनन्दात्मकं सुन्दरं यदस्ति तत् एतदर्थमुच्यते सदा सर्वदा यदि सुन्दरता दृश्यते तर्हि किमर्थं द्वेषं स्थापयति रागद्वेषकारणतः सुन्दरमपि असुन्दरं भवति रागद्वेषकारणतः हितकरमपि अहितकरं भवति अतः रागद्वेषं दूरं कुर्मः सर्वत्र आनन्दानुभूतिः अस्ति एतस्मात् कारणात् साधुजनानां कृते सर्वत्र कुत्रापि द्वेषः नास्ति सर्वत्र सुखमस्ति एवं सर्वत्र वयं यदि एतया दृष्ट्या इत्युक्ते आत्मस्वरूपदृष्ट्या अन्यूनं यावत् श्रुतं यावत् ज्ञातं तया दृष्ट्या यदि व्यवहारः क्रियते तदानीमपि जीवनं सुखपूर्णं सुखमयं तु भवत्येव अत्र तु स्वरूपबोधः अस्ति चेत् सः निरन्तरं सुखसागरे एव अस्ति
यतः सर्वत्र विद्यमानः परमात्मा परमात्मानं विहाय अन्यत् किमपि नास्ति। एतस्मात् कारणात् सुखं विहाय ज्ञानं विहाय नान्यत् किमपि वर्तते इत्यर्थः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः। प्रणाम स्वामीजी। धन्यवाद स्वामीजी। प्रणाम। धन्यवाद स्वामी। नमो नमः। धन्यवादः स्वामीजी। महोदय एतस्य श्लोकस्य अनुवर्तनम् अग्रिमवर्गे अपि किञ्चित् कर्तुं शक्यते वा? एकवारं रेकार्डिङ्ग् शृणोतु, अनन्तरम् आवश्यकं चेत् पृच्छतु। अस्तु। रेकार्डिङ्ग् शृणोति चेत् स्वयं किञ्चित् चिन्तनम् अधिकं भविष्यति। अहं तात्पर्यम् उक्तवान् अस्मि, आवश्यकं चेत् वदिष्यामि। अस्तु। विषयः एकः एव अस्ति, तदेव एकमेव विषयं किमस्ति, एकमेव वाक्यं वारं वारं वक्तुं न शक्यते। यतः तदेकमेव श्रुत्वा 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 जामिता भवति। जनाः ऐ लव् यू वदन्ति, कियत्पर्यन्तं वक्तुं शक्यते? कतिचन दिनानि अनन्तरं पर्याप्तम् अभवत् एकमेव श्रुत्वा, किमपि भिन्नं वदतु इति। एवमेव यदि परमात्मनः स्वरूपम् एकमेव स्वरूपं तद् एकमेव श्लोकम् अर्थात् एकमेव वाक्यमिति उच्यते चेत् जनाः जामिताः भवन्ति। अतः निरन्तरं तद्विषये चिन्तनीयं। भिन्न भिन्न शब्दैः एकमेव आशयं भगवान् भिन्न भिन्न श्लोकद्वारा वदन् अस्ति। अन्यथा कार्यं तु बहु पूर्णमेव समाप्तं, बहु पूर्वमेव समाप्तम् अस्ति। तदेव अस्ति अर्थः। एतत् एकवारं शृणुमः, श्रुत्वा पुनः आवश्यकं चेत् पृष्ठतः अपि पूर्वं गताः श्लोकाः अपि केचन प्रष्टव्याः चेत् प्रष्टुं शक्यते, चिन्ता नास्ति। अस्तु महोदय। अन्य मम अनुभवः अस्ति। इदानीं यदा यत्किमपि व्यवहारं वयं पश्यामः, तत्र भवामः, अहम् इति पृथक् कृत्वा तद् पश्यामः चेत् तावत् सुन्दरमस्ति इति अनुभवः प्राप्तः। तेन सह सङ्ग्रहणम् अप्राप्य, संयोजनम् अप्राप्य यत्किमपि अन्यथा वयं किं चिन्तयामः, मम कृते एतादृशव्यवहारः कृतः इति चिन्तयामः चेत् भिन्नरीत्या अस्माकं तु प्रक्रिया भवितुम् अर्हति। तत्र किञ्चित् कष्टं वा दुःखं वा तदा उत्पद्यमान अन्यरीत्या व्यवहारः वा किञ्चित् विचिन्त्य तद् अहम् इति पृथक् कृत्वा वयं पश्यामः चेत् तावद् विस्तरेण तत्रत्य स्थितिः अवगम्यते इति अनुभवं प्राप्तवती। सत्यं। उत्तम अनुभवः। महिमा अस्ति, सत्सङ्गस्य महिमा अस्ति। इदानीं संस्कृतभारतीप्रबोधनवर्गं प्रति गतवती खलु, तत्र एकस्मिन् विषये तादृश अनुभवः झटिति इतोपि अवगम्यते, तद् सम्यक् अवगम्यते। धन्यवादः। तर्हि मिलामः। धन्यवादः स्वामी। अस्तु, नमस्कारः। मिलामः। नमस्कारः।